श्रीदेवी बगलामुखी वर्णकवचम् प्रणवो मे शिरः पातु ललाटे ह्लीं सदावतु। बकारो भ्रूयुगं पातु गकारः पातु लोचने लकारः पातु मे जिह्वां मुकारं पातु मे श्रुतिं खिकारं पातु मे तालु सकारं चिबुकं तथा। वकारः पातु मे कंठं स्कन्धौ पातु दकारकः बाहुष्टकारकः पातु करौ पातु नकारकः स्तनौ वकारकः पातु चकारो हृदयं मम। मकारः पातु मे नाभौ खकारो जठरं मम। कुक्षिं पकारकः पातु दकारः पातु मे कटिं स्तकारो जघनं पातु भकारः पातु मे गुदं। गुह्यं यकारकः पातु जकारो वतु जानुनि ऊरुवकारकः पातु गुल्फौ पातु ककारकः। पादौ लकारकः पातु यकारोच्छिति सर्वदा। बुकारः पातु रोमाणि धीकारस्तु त्वचं तथा। विकारः पातु सर्वाङ्गे नकारः पातु सर्वदा। प्राच्यां शकारकः पातु दक्षिणास्यां यकारकः। वारुणीं ह्लीं सदा पातु कौबेर्यां प्रणवेन तु। भूमौ स्वकारकः पातु हकारोर्ध्वं सदावतु। ब्रह्मास्त्रदेवता पातु सर्वाङ्गे सर्वसन्धिषु। इति ते कथितं देवी दिव्यमक्षरपञ्जरम्। आयुरारोग्यसिद्ध्यर्थं महदैश्वर्यदायकं। लिखित्वा ताडपत्रे तु कंठे बाहौ च धारयेत्। देवासुरपिशाचेभ्यो भयं तस्य न हि क्वचित्। कर्मणेन सन्दर्शो त्रिषु लोकेषु सिद्ध्यते। महाभये राजे तु शतवारं पठेद्यहम्। गृहे रणे विवादे च सर्वापत्तिविमुच्यते। एतत् कवचमज्ञात्वा यो ब्रह्मास्त्रमुपासते न तस्य सिद्ध्यते मन्त्रः कल्पकोटिशतैरपि। प्रणवो मे शिरः पातु ललाटे ह्लीं सदावतु। बकारो भ्रूयुगं पातु गकारः पातु लोचने लकारः पातु मे जिह्वां मुकारं पातु मे श्रुतिं खिकारं पातु मे तालु सकारं चिबुकं तथा। वकारः पातु मे कंठं स्कन्धौ पातु दकारकः बाहुष्टकारकः पातु करौ पातु नकारकः स्तनौ वकारकः पातु चकारो हृदयं मम। मकारः पातु मे नाभौ खकारो जठरं मम। कुक्षिं पकारकः पातु दकारः पातु मे कटिं स्तकारो जघनं पातु भकारः पातु मे गुदं। गुह्यं यकारकः पातु जकारो वतु जानुनि ऊरुवकारकः पातु
गुल्फौ पातु ककारकः पादौ लकारकः पातु यकारोश्चिति सर्वदा बुकारः पातु रोमाणि धीकारस्तु त्वचं तथा विकारः पातु सर्वाङ्गे नकारः पातु सर्वदा प्राच्यां शकारकः पातु दक्षिणास्यां यकारकः वारुणीं ह्लीं सदा पातु कौबेर्यां प्रणवेन तु भूमौ स्वकारकः पातु हकारोर्ध्वं सदावतु ब्रह्मास्त्रदेवता पातु सर्वाङ्गे सर्वसन्धिषु इति ते कथितं देवी दिव्यमक्षरपञ्जरम् आयुरारोग्यसिद्ध्यर्थं महदैश्वर्यदायकम् लिखित्वा ताडपत्रे तु कण्ठे बाहौ च धारयेत् देवासुरपिशाचेभ्यो भयं तस्य न हि क्वचित् कर्मणेन सन्दर्शो त्रिषु लोकेषु सिद्ध्यते महाभये राजे तु शतवारं पठेद्यहं गृहे रणे विवादे च सर्वापत्तिविमुच्यते एतत् कवचमज्ञात्वा यो ब्रह्मास्त्रमुपासते न तस्य सिद्ध्यते मन्त्रः कल्पकोटिशतैरपि प्रणवो मे शिरः पातु ललाटे ह्लीं सदावतु बकारो भ्रूयुगं पातु गकारः पातु लोचने लकारः पातु मे जिह्वां मुकारं पातु मे श्रुतिं खिकारं पातु मे तालु सकारं चिबुकं तथा वकारः पातु मे कण्ठं स्कन्धौ पातु दकारकः बाहुष्टकारकः पातु करौ पातु नकारकः स्तनौ वकारकः पातु चकारो हृदयं मम मकारः पातु मे नाभौ खकारो जठरं मम कुक्षिं पकारकः पातु दकारः पातु मे कटिं स्तकारो जघनं पातु भकारः पातु मे गुदं गुह्यं यकारकः पातु जकारोऽवतु जानुनि ऊरुहकारकः पातु गुल्फौ पातु ककारकः पादौ लकारकः पातु यकारोश्चिति सर्वदा बुकारः पातु रोमाणि धीकारस्तु त्वचं तथा विकारः पातु सर्वाङ्गे नकारः पातु सर्वदा प्राच्यां शकारकः पातु दक्षिणास्यां यकारकः वारुणीं ह्लीं सदा पातु कौबेर्यां प्रणवेन तु भूमौ स्वकारकः पातु हकारोर्ध्वं सदावतु ब्रह्मास्त्रदेवता पातु सर्वाङ्गे सर्वसन्धिषु इति ते कथितं देवी दिव्यमक्षरपञ्जरम् आयुरारोग्यसिद्ध्यर्थं महदैश्वर्यदायकम् लिखित्वा ताडपत्रे तु कण्ठे बाहौ च धारयेत् देवासुरपिशाचेभ्यो भयं तस्य न हि क्वचित् कर्मणेन सन्दर्शो
त्रिषु लोकेषु सिद्ध्यते। महाभये राजेतु शतवारं पठेद्यहम्। गृहे रणे विवादे च सर्वापत्तिविमुच्यते। एतत् कवचमज्ञात्वा यो ब्रह्मास्त्रमुपासते न तस्य सिद्ध्यते मन्त्रः कल्पकोटिशतैरपि। इति श्री ईश्वर पार्वती संवादे बगलावरणकवचं सम्पूर्णम्। श्रीदेवी बगलामुखी वर्णकवचं प्रणवो मे शिरः पातु ललाटे ह्लीं सदावतु। बकारो भ्रूयुगं पातु गकारः पातु लोचने। लकारः पातु मे जिह्वां मुकारं पातु मे श्रुतिं। खिकारं पातु मे तालु सकारं चिबुकं तथा। वकारः पातु मे कण्ठं स्कन्धौ पातु दकारकः। बाहुष्टकारकः पातु करौ पातु नकारकः। स्तनौ वकारकः पातु चकारो हृदयं मम। मकारः पातु मे नाभौ खकारो जठरं मम। कुक्षिं पकारकः पातु दकारः पातु मे कटिं। स्तकारो जघनं पातु भकारः पातु मे गुदं। गुह्यं यकारकः पातु जकारो वतु जानुनि। ऊरुवकारकः पातु गुल्फौ पातु ककारकः। पादौ लकारकः पातु यकारोच्छिति सर्वदा। बुकारः पातु रोमाणि धिकारस्तु त्वचं तथा। विकारः पातु सर्वाङ्गे नकारः पातु सर्वदा। प्राच्यां शकारकः पातु दक्षिणास्यां यकारकः। वारुणीं ह्लीं सदा पातु कौबेर्यां प्रणवेन तु। भूमौ स्वकारकः पातु हकारोर्ध्वं सदावतु। ब्रह्मास्त्रदेवता पातु सर्वाङ्गे सर्वसन्धिषु। इति ते कथितं देवी दिव्यमक्षरपञ्जरम्। आयुरारोग्यसिद्ध्यर्थं महदैश्वर्यदायकम्। लिखित्वा ताडपत्रे तु कण्ठे बाहौ च धारयेत्। देवासुरपिशाचेभ्यो भयं तस्य न हि क्वचित्। कर्मणेन सन्दर्शो त्रिषु लोकेषु सिद्ध्यते। महाभये राजेतु शतवारं पठेद्यहम्। गृहे रणे विवादे च सर्वापत्तिविमुच्यते। एतत् कवचमज्ञात्वा यो ब्रह्मास्त्रमुपासते न तस्य सिद्ध्यते मन्त्रः कल्पकोटिशतैरपि। प्रणवो मे शिरः पातु ललाटे ह्लीं सदावतु। बकारो भ्रूयुगं पातु गकारः पातु लोचने। लकारः पातु मे जिह्वां मुकारं पातु मे श्रुतिं। खिकारं पातु मे तालु सकारं चिबुकं तथा। वकारः पातु मे कण्ठं स्कन्धौ पातु दकारकः। बाहुष्टकारकः पातु करौ पातु नकारकः।
स्तनौ वकारकः पातु चकारो हृदयं मम मकारः पातु मे नाभौ खकारो जठरं मम कुक्षिं पकारकः पातु दकारः पातु मे कटिं स्तकारो जघनं पातु भकारः पातु मे गुदं गुह्यं यकारकः पातु जकारो वतु जानुनि ऊरुवकारकः पातु गुल्फौ पातु ककारकः पादौ लकारकः पातु यकारोच्छिति सर्वदा बुकारः पातु रोमाणि धीकारस्तु त्वचं तथा विकारः पातु सर्वाङ्गे नकारः पातु सर्वदा प्राच्यां शकारकः पातु दक्षिणास्यां यकारकः वारुणीं ह्लीं सदा पातु कौबेर्यां प्रणवेन तु भूमौ स्वकारकः पातु हकारोर्ध्वं सदावतु ब्रह्मास्त्रदेवता पातु सर्वाङ्गे सर्वसन्धिषु इति ते कथितं देवी दिव्यमक्षरपञ्जरम् आयुरारोग्यसिद्ध्यर्थं महदैश्वर्यदायकम् लिखित्वा ताडपत्रे तु कण्ठे बाहौ च धारयेत् देवासुरपिशाचेभ्यो भयं तस्य न हि क्वचित् कर्मणेन सन्दर्शो त्रिषु लोकेषु सिद्ध्यते महाभये राजे तु शतवारं पठेद्यहम् गृहे रणे विवादे च सर्वापत्तिविमुच्यते एतत् कवचमज्ञात्वा यो ब्रह्मास्त्रमुपासते न तस्य सिद्ध्यते मन्त्रः कल्पकोटिशतैरपि प्रणवो मे शिरः पातु ललाटे ह्लीं सदावतु बकारो भ्रूयुगं पातु गकारः पातु लोचने लकारः पातु मे जिह्वां मुकारं पातु मे श्रुतिं खिकारं पातु मे तालु सकारं चिबुकं तथा वकारः पातु मे कण्ठं स्कन्धौ पातु दकारकः बाहुष्टकारकः पातु करौ पातु नकारकः स्तनौ वकारकः पातु चकारो हृदयं मम मकारः पातु मे नाभौ खकारो जठरं मम कुक्षिं पकारकः पातु दकारः पातु मे कटिं स्तकारो जघनं पातु भकारः पातु मे गुदं गुह्यं यकारकः पातु जकारो वतु जानुनि ऊरुवकारकः पातु गुल्फौ पातु ककारकः पादौ लकारकः पातु यकारोच्छिति सर्वदा बुकारः पातु रोमाणि धीकारस्तु त्वचं तथा विकारः पातु सर्वाङ्गे नकारः पातु सर्वदा प्राच्यां शकारकः पातु दक्षिणास्यां यकारकः वारुणीं ह्लीं सदा पातु कौबेर्यां प्रणवेन तु भूमौ स्वकारकः पातु हकारोर्ध्वं सदावतु
ब्रह्मास्त्रदेवता पातु सर्वांगे सर्वसन्धिषु इति ते कथितं देवी दिव्यमक्षरपञ्जरम् आयुरारोग्यसिद्ध्यर्थं महदैश्वर्यदायकम् लिखित्वा ताडपत्रे तु कंठे बाहौ च धारयेत् देवासुरपिशाचेभ्यो भयं तस्य न हि क्वचित् कर्मणेन सन्दर्शो त्रिषु लोकेषु सिद्ध्यते महाभये राजे तु शतवारं पठेद्यहं गृहे रणे विवादे च सर्वापत्ति विमुच्यते एतत् कवचमज्ञात्वा यो ब्रह्मास्त्रमुपासते न तस्य सिद्ध्यते मन्त्रः कल्पकोटिशतैरपि इति श्री ईश्वर पार्वती संवादे बगलावरणकवचं सम्पूर्णम्। श्रीदेवी बगलामुखी वर्णकवचं प्रणवो मे शिरः पातु ललाटे ह्लीं सदावतु बकारो भ्रूयुगं पातु गकारः पातु लोचने लकारः पातु मे जिह्वां मुकारं पातु मे श्रुतिं खिकारं पातु मे तालु सकारं चिबुकं तथा वकारः पातु मे कंठं स्कन्धौ पातु दकारकः बाहुष्टकारकः पातु करौ पातु नकारकः स्तनौ वकारकः पातु चकारो हृदयं मम मकारः पातु मे नाभौ खकारो जठरं मम कुक्षिं पकारकः पातु दकारः पातु मे कटिं स्तकारो जघनं पातु भकारः पातु मे गुदं गुह्यं यकारकः पातु जकारो वतु जानुनि ऊरुवकारकः पातु गुल्फौ पातु ककारकः पादौ लकारकः पातु यकारोश्चिति सर्वदा बुकारः पातु रोमाणि धीकारस्तु त्वचं तथा विकारः पातु सर्वांगे नकारः पातु सर्वदा प्राच्यां शकारकः पातु दक्षिणास्यां यकारकः वारुणीं ह्लीं सदा पातु कौबेर्यां प्रणवेन तु भूमौ स्वकारकः पातु हकारोर्ध्वं सदावतु ब्रह्मास्त्रदेवता पातु सर्वांगे सर्वसन्धिषु इति ते कथितं देवी दिव्यमक्षरपञ्जरम् आयुरारोग्यसिद्ध्यर्थं महदैश्वर्यदायकम् लिखित्वा ताडपत्रे तु कंठे बाहौ च धारयेत् देवासुरपिशाचेभ्यो भयं तस्य न हि क्वचित् कर्मणेन सन्दर्शो त्रिषु लोकेषु सिद्ध्यते महाभये राजे तु शतवारं पठेद्यहं गृहे रणे विवादे च सर्वापत्ति विमुच्यते एतत् कवचमज्ञात्वा यो ब्रह्मास्त्रमुपासते न तस्य सिद्ध्यते मन्त्रः कल्पकोटिशतैरपि प्रणवो मे शिरः पातु
ललाटे ह्लीं सदावतु बकारो भ्रूयुगं पातु गकारः पातु लोचने लकारः पातु मे जिह्वां मुकारं पातु मे श्रुतिं खिकारं पातु मे तालु सकारं चिबुकं तथा वकारः पातु मे कण्ठं स्कन्धौ पातु दकारकः बाहुष्टकारकः पातु करौ पातु नकारकः स्तनौ वकारकः पातु चकारो हृदयं मम मकारः पातु मे नाभौ खकारो जठरं मम कुक्षिं-पकारकः पातु दकारः पातु मे कटिं स्तकारो जघनं पातु भकारः पातु मे गुदं गुह्यं यकारकः पातु जकारो वतु जानुनी ऊरुवकारकः पातु गुल्फौ पातु ककारकः पादौ लकारकः पातु यकारोच्छिति सर्वदा बुकारः पातु रोमाणि धीकारस्तु त्वचं तथा विकारः पातु सर्वाङ्गे नकारः पातु सर्वदा प्राच्यां शकारकः पातु दक्षिणास्यां यकारकः वारुणीं ह्लीं सदा पातु कौबेर्यां प्रणवेन तु भूमौ स्वकारकः पातु हकारोर्ध्वं सदावतु ब्रह्मास्त्रदेवता पातु सर्वाङ्गे सर्वसन्धिषु इति ते कथितं देवी दिव्यमक्षरपञ्जरम् आयुरारोग्यसिद्ध्यर्थं महदैश्वर्यदायकम् लिखित्वा ताडपत्रे तु कण्ठे बाहौ च धारयेत् देवासुरपिशाचेभ्यो भयं तस्य न हि क्वचित् कर्मणेन सन्दर्शो त्रिषु लोकेषु सिद्ध्यते महाभये राजे तु शतवारं पठेद्यहं गृहे रणे विवादे च सर्वापत्तिविमुच्यते एतत् कवचमज्ञात्वा यो ब्रह्मास्त्रमुपासते न तस्य सिद्ध्यते मन्त्रः कल्पकोटिशतैरपि प्रणवो मे शिरः पातु ललाटे ह्लीं सदावतु बकारो भ्रूयुगं पातु गकारः पातु लोचने लकारः पातु मे जिह्वां मुकारं पातु मे श्रुतिं खिकारं पातु मे तालु सकारं चिबुकं तथा वकारः पातु मे कण्ठं स्कन्धौ पातु दकारकः बाहुष्टकारकः पातु करौ पातु नकारकः स्तनौ वकारकः पातु चकारो हृदयं मम मकारः पातु मे नाभौ खकारो जठरं मम कुक्षिं-पकारकः पातु दकारः पातु मे कटिं स्तकारो जघनं पातु भकारः पातु मे गुदं गुह्यं यकारकः पातु जकारो वतु जानुनी ऊरुवकारकः पातु गुल्फौ पातु ककारकः पादौ लकारकः पातु यकारोच्छिति सर्वदा
बुकारः पातु रोमाणि धीकारस्तु त्वचं तथा विकारः पातु सर्वाङ्गे नकारः पातु सर्वदा प्राच्यां शकारकः पातु दक्षिणास्यां यकारकः वारुणीं ह्लीं सदा पातु कौबेर्यां प्रणवेन तु भूमौ स्वकारकः पातु हकारोर्ध्वं सदावतु ब्रह्मास्त्रदेवता पातु सर्वाङ्गे सर्वसन्धिषु इति ते कथितं देवी दिव्यमक्षरपञ्जरम् आयुरारोग्यसिद्ध्यर्थं महदैश्वर्यदायकम् लिखित्वा ताडपत्रे तु कण्ठे बाहौ च धारयेत् देवासुरपिशाचेभ्यो भयं तस्य न हि क्वचित् कर्मणेन सन्दर्शो त्रिषु लोकेषु सिद्ध्यते महाभये राजे तु शतवारं पठेद्यहम् गृहे रणे विवादे च सर्वापत्तिविमुच्यते एतत् कवचमज्ञात्वा यो ब्रह्मास्त्रमुपासते न तस्य सिद्ध्यते मन्त्रः कल्पकोटिशतैरपि इति श्री ईश्वर पार्वती संवादे बगलावरणकवचं सम्पूर्णम्।